ராம் ராம், வாழ்க வளமுடன். வாய்ஸ் ஆஃப் காஞ்சி நேயர் அனைவருக்கும் இனிய மாலை வணக்கம். ஸ்ரீ லலிதா சகஸ்ரநாமம் 153லேருந்து. பரஞ்சோதே பரந்தாமா பரமானு பராத்பரா பாசஹஸ்தா பாசஹந்திரே பரமந்திர விபேதினி மூர்த்தா மூர்த்தா நித்யத்ருப்தா முனிமானசஹம்சிகா சத்யவ்ருதா சத்யரூபா சர்வாந்தர்யாமினி சதி பிரம்மாணி பிரம்ம ஜனனி பகுரூபா புதார்ஜிதா பிரஷவித்ரே பிரஷண்டாக்ஞா பிரதிஷ்டா பிரகடாகிருதிः பிராணேஸ்வரி பிராணதாத்ரி பஞ்சாஷத் பீடரூபிணி விஸ்ருங்கலா விவிக்தஸ்தா வீரமாதா வியத்பிரசோஹ முகுந்தா முக்தி நிலையா மூல விக்கிரகரூபிணி பாவஜ்ஞா பவரோகக்னி பவசக்ர பிரவர்தினி छन्दसारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिरुत्तमा वैभवा वर्णरूपिणी जन्म मृत्यो जराब्दत्त जनविश्रान्तिदायिनी सर्वोपनिषदुद्गुष्टा शान्त्यदीदकलात्मिका गम्भीरा गगनान्दस्था गर्विता गानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्धविग्रहा कार्यकारणनिर्मुक्ता कामकेलितरङ्गिता कणकणहताडङ्गा लीला विग्रहधारिणी अजाक्षय विनिर्मुक्ता मुक्ता क्षिप्रप्रसादिनी अन्तर्मुख समाराध्या बहिर्मुखस्तुर्लभा त्रये त्वर्गनिलया त्रिस्ता त्रिपुरमालिनी निरामया निरालम्पा स्वात्मा रामा सुधाश्रुतिः संसारभङ्ग निर्मग्न समुद्धरण पण्डिता यज्ञप्रिया यज्ञकर्तृर्यजमानस्वरूपिणी धर्माधारा धनाध्यक्षा धनधान्यविवर्धिनी विभ्रप्रिया विभ्ररूपा विश्वभ्रमणकारिणी विश्वक्रासा विद्रुमापा वैष्णवी विष्णुरूपिणी अयोनिर्योनि निलया कूटस्था कुलरूपिणी वीरकोष्टिप्रिया वीरा नैष्कर्म्या नादरूपिणी विज्ञानकलना कल्या विदग्धा बैन्दवासना तत्त्वादिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी सव्या बसव्यमार्गस्था सर्वाभद्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरचमर्चिता चैतन्यार्घ्यसमाराध्या चैतन्यकुसुमप्रिया सदोदिता सदा दुष्टा दरुणादित्यपाडला दक्षिणा दक्षिणाराध्या तरस्मेरमुखाम्बुजा कौलिनी केवला नर्य कैवल्यपददायिनी स्तोत्रप्रिया स्तुतिमदे श्रुतिसंस्तुतवैभवा। मनस्विनी मानवदे महेशे मङ्गलाङ्कृतिः। विश्वमादा जगद्दात्रे विशालाक्षे विरागिनी। प्रकल्पा परमोदारा परामोदा मनोमयी। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी। पञ्चयज्ञप्रिया पञ्चप्रेतमञ्जादिशायिनी। पञ्चमी पञ्चभूतेशी पञ्चसंयोगशालिनी। शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी। धरा धरसुधा धन्या धर्मिणे धर्मवर्धिनी। लोकाधीता गुणाधीता सर्वाधीता समात्मिका। बन्धुककुसुमप्रज्ञा बाला लीला विनोदिनी। सुमङ्गले सुगगरे सुवेषाढ्या सुवासिनी। सुहासिन्यर्चन प्रीता शोभना शुद्धमानसा। बिन्दुदर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका। दशमुद्रा समाराध्या त्रिपुरा शिवशङ्करे। ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी। योनिमुद्रा त्रिकण्डेशे त्रिगुणाम्बा त्रिकोणका। अनकाद्भुतचारिद्रा वाञ्छितादप्रदायिनी। अभ्यासादिशयज्ञाता षट्त्वादीतरूपिणी। अव्याजकरुणामूर्तिः अज्ञानध्वान्तदीपिका। आपालगोपविदिता सर्वानुल्लङ्घ्य शासना। श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। श्रीशिवा शिवशक्त्यैकरूपिणी லலிதாம்பிகா. இந்த ஸ்ரீசக்கரராஜ நிலையாவை மட்டும் அந்த 2 ஸ்லோகத்தை 3 தடவை சொல்லி முடிக்கணும். ஸ்ரீசக்கரராஜ நிலையா ஸ்ரீமத் திரிபுரசுந்தரி. ஸ்ரீசிவா சிவசக்தியைக்கரூபிணி லலிதாம்பிகா. श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। श्रीशिवा शिवशक्त्यैकरूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नाम्नां साहस्रकं जगुः। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्री हयग्रीव अगस्त्य संवादे श्री ललिता सहस्रनाम स्तोत्रकथनं सम्पूर्णम्. தாயே சரணம், லலிதாம்பா சரணம். மதுரை மீனாட்சி காமாட்சி எல்லா அம்பாலையும் நினைச்சு இந்த ஆடியில இத சொல்லி முடிக்கிறதுக்கு அம்பாலோட அனுகிரகம் இதை கேட்கறதுக்கு இருந்தாதான் நமக்கும் முடியும். இந்த பதிவு உங்க எல்லாருக்குமே பிடிச்சிருக்கும். லைக் பண்ணுங்க, ஷேர் பண்ணுங்க, பெல் பட்டனை கிளிக் பண்ணுங்க, சப்ஸ்கிரைப் பண்ணுங்க, கமெண்ட்ஸ் பாக்ஸ்ல கமெண்ட்ஸ் போடுங்க. ஸ்ரீ மகாபரிவா திருவடிகளே சரணம். இச்சாசக்தி ஞானசக்தி கிரியாசக்தி ஸ்வரூபி. நல்லதே நடக்கும், ஆனந்தமா இருப்போம் நண்பர்களே. வாழ்க வளமுடன்.